Start. Jai Start. Guru Datta. My name is Mokshit. My mother's name is Lakshmi Durga. My father's name is Naga Srinivasulu. And I'm studying in 6th grade. I'm going to chant the chapter 17. Shraddha Traivibhagi Yoga. Om Sri Krishnaya Paramatmane Namaha. अथ सप्तदशोऽध्यायः श्रद्धात्रयविभाग योगः अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठात् का कृष्ण सत्तमाहोरजस्तमः श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनं स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः यजन्ते सात्विका देवान् यक्षरक्षाक्षिराजसाः प्रेता भूतगणां शाने यजन्ते तामसा जनाः आशात्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मञ्जीवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्तपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तदा दानं तेषां भेदमिमं शृणु आयुः सत्त्वबलारोग्य सुखस्प्रीतिविवर्धनाः रस्या स्निग्धासुराहुद्याः आहार सात्विकप्रियाः कट्वं ललवनात्युष्ण तीक्ष्णरूक्षविदाहिनः आहारा राजसस्यस्ताः दुःखशोकमयप्रदाः यातयामं गतरसं पूतिपरेषु तं चेत् उच्छिष्टमपि च मेद्यं भोजनं तामसप्रियम् अपलाकाञ्चिभिर्यज्ञाः विधिदुष्टो युज्यते ज्येष्ठव्यमेवेति मनः समादाय स सात्विकः अभिसन्धाय तु फलं दम्भहत्तमपि चैव यत् क्रियते तदिह प्रोक्तम् युज्यते परतश्रेष्ठा तयज्ञं विधिराजसं विधिहीनमसृष्टानं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवाद्विजगुरुप्राज्ञा पूजनं शोचमाधवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं चेत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तव उच्यते अनु मनः प्रसादः सौम्यत्वं मौनमात्मनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते तद्दया परया तप्तं तपस्तत्त्रिविधं नरैः अपलाकाञ्चिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोधर्मेण चैव यत् क्रियते तदिह प्रोक्तं राजसं जलमाद्रवं मनः मूढग्राहेणात्मनो यत् क्रियते क्रिय पीडया क्रियते तपः पुरोत्युत्सादनार्थं वा तत्तमसमुदाहृतं धातुविमिति यद्दानं तपात्रिविशदीय पात्रेभ्यश्च दीयते देशे काले च पात्रे च तद्दानं सात्विकं श्रुतम् यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः
क्रियते च परिक्लिष्टं तद्दानं राजसंस्कृतम् आदेशकाले यद्दानं तपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तमसमुदाहृतम् ॐ तत्सदिति ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधस्मृतः ब्राह्मणस्तेन वेदाश्च जिज्ञासा विहितः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनं तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दपार्थयुज्यते यज्ञे तपसि दाने च सिद्धिस्ततिति चोच्यते कर्म चैव तदार्थीयं सदित्येव विधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न जातः प्रेतिनो ह्यः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। థ్యాంక్ యూ. జై గురుదత్త. ఎండింగ్స్ జయగుదత్త నాన్న ఎండింగ్స్ మిస్టేక్స్ పోతున్నాయి, ప్లస్ దీర్ఘాస్ కూడా చాలా సో మెనీ దీర్ఘాస్ ఆర్ మిస్సింగ్. ఓకేనా? క్లారిటీ, కొన్ని వర్డ్స్ క్లారిటీ లేవు, అది చూసుకున్నాను. బాగుంది. థ్యాంక్ యూ మ్యామ్.